श्रीगुरुभ्यो नमः। हरिः ओम्। ध्रुवा अस्मिन् ध्रुवा अस्मिन् गोपतो गोपता अस्मिन् ध्रुवा अस्मिन् गोपतो गोपता अस्मिन् गोपतो स्यात् गोपता अस्मिन् गोपतो स्यात् गोपतो स्यात् भक्वे स्यात् गोपतो स्यात् भक्वेः गोपता इति गोपतो स्यात् भक्वे स्यात् भक्वे यजमानस्य भक्वे स्यात् भक्वे यजमानस्य भक्वेर्यजमानस्य पशोन्यजमानस्य भक्वेर्यजमानस्य पशोन्यजमानस्य पशोन् पाहि पशोन्यजमानस्य पशोन् पाहि पशोन् पाहि पशोन् पाहि वसोन् पाहि पशोन् पाहि वसोः पाहि वसोन् पाहि वसोः पवित्रं वसोः पाहि वसोः पवित्रम् वसोः पवित्रं वसोः पवित्रमस्यसि पवित्रं वसोः पवित्रमसि पवित्रमस्यसि पवित्रमसि असीत्यसि।